भागवतम प्रथम स्कंध अथ चतुर्दशोध्याय सूत उवाच संप्रस्थिते द्वारकायां जिष्णो बंधु दिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं व्यतितः कतिचिन्यास्याद् तदा नायत्ततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरुद्वहः कालस्य च गतिं रौद्राम् विपर्यस्तु तधर्मिणः पापी यशिं नृणां वार्तां क्रोध लोभानृतात्मनां जिम्रप्रायां व्यवहृतं साठ्यमिश्रं चौसौहृदं पितृमात्रे सुहृद्भ्रातृ दम्पतीनां च कङ्कणं निमित्तान्यत्यरिष्टानि काले त्वनुगते नृणां लोभाद्य धर्म प्रकृतिं दृष्टो वाचानुजं नृप युधिष्ठिर उवाच संप्रेषितो द्वारकायां जिष्णुर्बन्धु दिदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं गतः सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतुर्नाहं वेदे दमञ्जसा अपि देवर्षिनादिष्टः सकालोऽयमुपस्थितः यदात्मानोऽङ्ग्यमाक्रीडं भगवानुत्सिशिक्षति यस्मान्नः सम्पदो राज्यं दारः प्राणः कुलं प्रजः आसन् सपत्नविजयो लोकाश्च यदनुग्रहात् पश्योत्पातान्नरव्याघ्र दिव्यान् भौमान् सदेहिकान् दारुणान् संसतो दूरां भयं नो बुद्धिमोहनम् उबक्षिबाहवो मध्यं स्फुरन्त्यङ्ग्य पुनः पुनः बेपथुश्चापि हृदये आराध्यास्यन्ति विप्रियं शिवै स्योद्यन्तमादित्यमभिरोत्य नलानना मामङ्गसारमोयमभिरेभ्यत्यभिरुवत् सस्तः कुर्वन्ति मां सव्यं दक्षिणं पशवौ परे बाह्यांश्च पुरुषव्याघ्र लक्षये रुदतो मम मृत्युदूतः कपोतोय मुलूकः कम्पयन् मनः प्रत्युलूकश्च कुव्यानैरनिद्रौ शून्यमिच्छतः धूम्रादिशः परिधयः कम्पते बहुसहाद्रिभिः निर्घातश्च महांस्तात साकं च स्तनयुत्मिभिः वायुर्वाति खरस्पर्शो रजसा विसृजंस्तमः अश्रिग्वर्षंस्ति जलदा बीभत्समिव सर्वतः सूर्यं हतप्रभं पश्य ग्रहमर्दं मिथो दिभिः ससाङ्कुलैर्भूतगणैर्ज्वलिते इव रोदसी नद्यो नद्याश्च क्षुवितः सरांसि च मनांसि च न जलत्याग्निराज्येन कालोऽयं किं विधास्यति न पिबन्ति स्तनं वत्सा न दुज्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो नार्यस्यं भ्रीसभाव्रजे दैवतानि रुदस्तीव स्विदस्ति झ्य चलन्ति च इमे जनपदाग्रामः पुरोद्यानाकराश्रमः भ्रष्टश्रियो निरानन्दो किमघं दर्शयन्ति नः मन्य एतैर्महोत्पातैर्नूनं भगवतः पदैः अनन्यपुरुषश्रीभिर्हीना भूरृतसौभगा इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्यः कपिध्वजः तम्पादायोर्निपति तमा यथा पूर्वमातुरम् अधोवदनमविन्दुन् सृजन्तं नयनाब्जयोः विलोक्यद्विघ्नहृदयो विच्छाय मनुजं नृपः पृच्छति स्म सृहिन्मध्ये संस्मरन्नारदेरितम् युधिष्ठिर उवाच कच्चिदानर्तपुर्यां नः स्वजनः सुखमासते मधुभोजदशार्हारः सात्वतान्धकवृष्णयः शूरो माता महाकच्चित् स्वस्त्यास्ते व्याथमारिषः मातुलः सानुजः कच्चित् कुशल्या नकदुन्दुभिः सप्त स्वसारसपत्नी मातुलान्यः सहात्मजः आसते सस्नुषः क्षेमं देवकी प्रमुखा स्वयं कच्चिद् राजा हुको जीव तस्य पुत्रोऽस्य चानुजः
ऋदिकः स सुतो क्रूरो जयन्त्य गदसारणः आसते कुशलं कच्चिद् ये च शत्रु जिदादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः प्रद्युम्नः सर्वविष्णीनां सुखमास्ते महारथः गंभीररो य निरुद्धो वर्धते भगवानुत सुषेणश्चारुदेष्णश्च साम्बो जाम्बवती सुतः अन्ये च कार्ष्णी प्रवरः सपुत्रा ऋषवादयः तथैवानुचरः सौरेः श्रुतदेवोद्धवादयः सुनन्दनन्दशिष्णान्या ये चान्ये सात्वतर्षभः अपि स्वस्त्या सते सर्वे रामकृष्णभुजाश्रयः अपि स्मरन्ति कुशलमस्माकं बद्धसौहृदः भगवानपि गोविन्दो ब्रह्मण्ये भक्तवत्सलः कच्चित्पुरे सुधर्मायां सुखमास्ते सुहृद्वृतः मंगलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्भोधा वाद्येनन्तसखः पुमान् यद्बाहुदण्डगुप्तायां सपुर्यां यदवोर्चितः क्रीडन्ति परमानन्दं महापौरोसिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयोद्यष्टसहस्रयोसितः निर्जित्य सङ्ख्ये त्रिदिदांस्तदाशिषो हरन्ति वज्रायुधवल्लभोचितः यद्बाहुदण्डाभ्युदयानुजीविनो यदुप्रवीराह्य कुतो भयामुः अधिक्रमन्त्यङ्घ्रीभिरारितां बलात् सभ्यां सुधर्मां सुरसत्तमोचिताम् कच्चित्तेन मयङ्तात भ्रष्टतेजाभिभासि मे अलब्धमानोऽवज्ञातः किं वा तात चिरेसितः कच्चिन्ना विहतो भावैः शब्दाधिभिरमङ्गलैः न दत्तमुक्तमथिभ्य आशया यत्प्रतिश्रुतम् कच्चित्त्वं ब्राह्मणं बालं गाम्वृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्त्वं नात्याक्षिः शरणप्रदः कच्चित्त्वं नागमोगम्यं गम्यं वा सतकृतां स्त्रियं पराजितो वाथ भवान् नोत्तमैर्न समैपथि अपि स्वित्पर्यभुङ्क्थास्त्वं सम्भोज्यान् वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान्न यदक्षमं कच्चित् पृष्ठतमेनाथ हृदयेनात्मबन्धुना शून्येऽस्मि रहितो नित्यं मन्यसेत्यन्यथा नरुक् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरवितर्को नाम चतुर्दशोऽध्यायः।